गणेशो गणपतिभ्यो नमो नमः देवेभ्यो विश्वरूपेभ्यो नमो नमः महानारायण गारु शिवविष्टाय नमो वेषुस्तमाय देशवदे नमो हर्षाय नमो हराय नमो भरदे नमो दक्षिणे नमो वृद्धाय नमो मूर्धने नमो अग्रयाय नमो समाय नमो अनवेदाय नमो शीघ्रियाय हेभ्याय नमो ऊर्म्याय नमो स्पन्याय नमो स्रोतस्याय द्विवेभ्याय नमो ज्येष्ठाय निष्ठाय नमो पूर्वजाय नमो भरजाय नमो मध्यमाय नमो गर्भाय नमो घञ्जाय नमो रुद्रजाय नमो सोभ्याय नमो प्रधर्याय नमो याम्याय दक्षेम्याय नमो भर्याय खल्याय नमो स्तोक्याय नमो धान्याय नमो वन्याय नमः श्रवाय श्रवाय नमः आशिषेनाय सुरथाय नमः शूराय नमः भिन्नवे नमो ब्रह्मणे च नमो बिल्बने च कवितने नमः श्रुताय श्रुतसेनाय च नमो दुम्दुभ्याय हरण्याय नमो धृष्टवे च प्रपुरुषाय नमो धूताय च प्रहिताय च नमो ऋषङ्गिणे जेषु शिवदे नमः सेक्षणेशवे च जुधने नमः स्वादुभाय च सुधम्परे च नमः श्रुत्याय च वत्स्याय च नमः काट्याय च नीप्याय च नमः सूर्याय च सरस्याय च नमो नान्याय च वैशन्ताय नमः कूप्याय भट्याय नमो वृष्याय वृष्याय नमो मेघ्याय विद्युत्याय नमः ईध्रजाय धव्याय नमो रेष्म्याय नमो वास्तव्याय वास्तुभाय नमः सोमाय रुद्राय नमः साम्राय रुणाय नमः शङ्गाय नमो शुभदये नमः उग्राय नमो अग्रे वधाय दूरे वधाय नमो हन्त्रे हनीयसे नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे नमः शङ्कराय यस्कराय नमः शिवाय शिवधराय नमः तीर्थ्याय गौल्याय नमः भार्याय नमः प्रतरणाय नमः आधार्याय आद्याय नमः शिष्याय भेन्याय नमः सिगत्याय प्रभाह्याय नमः हिरण्याय प्रवत्याय नमः केगोशराय दक्षजनाय नमः कवर्तने पुरस्तजे नमो गृह्याय नमः स्तल्प्याय गेह्याय नमः काट्याय गह्वरेष्ठाय नमो हरय्याय भेष्याय नमः पागोधव्याय नमः शुष्याय हृत्याय नमो लोप्याय लप्याय नमः ऊर्व्याय सूर्म्याय नमः पर्ण्याय पर्णसद्याय नमो अभिघ्नते नमः आख्यते प्रख्यते नमो वक्किरिकेभ्यो देवानागो हृदयेभ्यो नमो विक्षेणकेभ्यो नमो विचिन्वत्केभ्यो नम आमे वत्केभ्यः श्रावे अन्धसस्वते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मा रोमो येषां किञ्चनामवतु यादे रुद्रशिवाधनो शिवा विश्वाः भेषजे शिवा रुद्रस्य भेषजे तया रोमृणजीवसे इमागो रुद्राय भवसे कवर्तिने क्षयद्वीराय प्रभरामहे मदौ यथा नश्यवसद्विवधे विश्वं पुष्टङ्गामे अस्मिन्ननादनो मृणानो रुद्रोदरो मजस्कृति क्षयद्वीराय नमसा विधेमदे यच्छञ्जजोष्टवरराजजे पिता ततश्चामतवरद्रप्रणीतौ मानो महांत उदमानो भगं मानवक्षंत उदमानवक्षतौ मानो वधे पितरं मोदभादरं प्रजामानः सर्वो रुद्ररेरिषः मानस्तोकेतन जयमान आजुषमानो गोषमानो अश्वेश्वरेरिषः वीरान् मानो रुद्रभामितो वधीरः विश्वन्तो रवसा विधेवते आरात्ये गोग्ध उदपूरुषघ्ने क्षजद्वीराय सम्भ्रमस्मैते अस्तु रक्षाजनो अधिजदेव प्रोष्यधाजनः शर्म यच्छद्विवरहाः हि श्रुतङ्गर्तसंयमानो मृगन्न भीममुपहत्रमुग्रं रुणाजरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव बन्धुसेनाः परिणो रुद्रस्य हेतिर्वृणक्तुपरिद्वेषस्य दुर्मतिरघायोः अवस्थिरा मघवध्यस्तरश्वमेघस्तो गायतनयाय मृडय मेढुष्टमशपतमशिवो नः सुमना भव परमे वृक्षायुधौ निधाय कृत्यं वसाराजरिपिनाकौ बिभ्रदाकहे विगिरितविलोहितनमस्ते अस्तु भगवः यास्ते सहस्रगो हेतजोऽन्यमस्मन्निव बन्धुताः सहस्राणि सहस्रधा बाहुगोस्तव हेतजः तासामीशानो भगवः पराजय रामुखाकृते सहस्राणि सहस्रशो ये रुद्राधिभूम्याम् येषागो सहस्रयोजने वधन्वारि तन्मसि अस्मिन्महत्यर्नवेन्दरिक्षे भवाधि नीलग्रीवाश्रितिकण्ठाः शर्वा अधः क्षमाधराः नीलग्रीवाश्रितिकण्ठादिवगो रुद्रा उपश्रिताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कवर्तिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथां पथि रक्षय ऐलभृता यव्युधः ये तीर्थानि प्रचरन्ति सुगावन्तोरशङ्किनः य एतावन्तश्च भूयागोंशस्य रुद्राविदस्थिरे तेषागो सहस्रयोधने भजन्वारितन्मसि नमो रुद्रेभ्यो ये पृथिव्यां येन्द्र
अंतरिक्षेजे दिविजे शावन्नं वासो वर्षविषपदे ह्यादशप्राचेतदशदक्षिणादशप्रदेशेर्तशोदे चेर्तशोर्धातेभ्यो तस्तेनो मुणेतुते तेजं विष्णोजश्च रात्रे तदं भोजं भेदधामि प्रजं पगमिषामहे सुगन्धें पुष्टिवर्धनं पूर्वारुकयबन्धा मृत्योर्मुक्षीरामुरार यो रुद्रो अग्नो अप्सुयमोहधिभिर्यो रुद्रो विश्वाभुवनार्वेदतस्मै रुद्राय नमो अदो एते सहस्रभयनो मृत्योमृत्याय हन्तवे ता यज्ञस्य वाययासभानवयामहे मृत्यवे स्वाहा प्राणानां ग्रन्थेरसिरो विशान्ताः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि तथा शिवो यद्धस्तमे बर्हिष्टमे वेदष्टमे धिष्णयाष्टमे गुरुष्टमे वराष्टमे गावाष्टमे स्वरवष्टमे भुवनाष्टमे धिजवनेतमे द्रोणकरष्टमे वायव्यायतमे भूतभृत्तम आगे धर्ममे अभिधानमे उभासमे सदष्टमे पुरोणाशाष्टमे पदराष्टमे पभृतष्टमे स्वगाकारष्टमे अग्निष्टमे वायुर्वाय स्थानं नमोत्तयामि అనే దాంట్లో నీళ్ళు ఇవ్వరా నీళ్ళు ఇవ్వండి అక్కడ నీళ్ళు దాంతో ओम मनोन्मनाय नमः ताम्बूलं समर्पयामि ताम्बूलचर्वणानन्तरं शुद्धाचमनं समर्पयामि घोरखेदनीराजनम् सर्वभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः नीराजनान्ते रुद्धाचमनं समर्पयामि पुरुषाय विद्महे महादेवाय धीमहि हर हर महादेव पुरुषाय विद्महे महादेवाय धीमहि अष्टमवाराभिषेके भगवान् सर्वात्मकः सर्वं श्री उमामहेश्वरस्तु प्रेणादिपूर्वोक्त एवं गुणविशेषविशिष्टायां शुभतिथौ श्री परमेश्वरबुद्धिश्च श्री परमेश्वरप्रीत्यर्थम् अन्यसहायेन अष्टमवाराभिषेचनं करिष्यामहे नवमवाराभिषेचनं करिष्यामहे परमेश्वराय नमः निर्माल्यं विसृज्य सद्योजातं प्रपद्यामित्यावाहया सद्योजातये नमो नमः सिंहासनं दोत्तयामि भवेन पादारम्भवाद्यं दोत्तयामि तारम्भ्यर्घ्यं दोत्तयामि भवोद्धवाय नमः मुखे आचमनं दोत्तयामि वामदेवाय नमः स्नानम् पंचमभूतो नैषवे नमः नमस्ते सुधन्वने अभ्यां दयामः यादशतमाश्वं भवते हरोहजिताय तत्यानोर्दं आदे रुद्रशिलाधनोरघोरावाभगासिनी दयानन्दमाहन्तमयाविहन्ताभिदाविदे पुरुषञ्जगतो शिवेर्दात्वाग्रदात्सावदामयधानसर्वं जगद्जगत्पुरो समनासुदोऽप्तापनमो देव्याभ्यो हेव सर्वास्याभाग्यः रोयताम्रो
అవదత్తదరసకం దాత్రాం శబ్దజనేన త్రిల్యానాం ఖాద్వానస్మృతానే సన్నస్తేషవాభనతసగృహే యాతే హేతవేణ సమస్తే భవతే సర్వోయాస్మాన్ విసదస్మయక్ష్మయా పరిభుజా నమస్తే స్వాయుధాజానాదస్తవే వాభ్యాసే నమః ధర్మణే ప్రజాధర్మణే విశ్వః अथो यजुस्तवारे अस्मन्नसाहित नमस्ते अस्त भगवान् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रायकालाय कालाकीर्तनाय जगन्नाथाय जयाय सर्वेश्वराय देवाय श्री महादेवाय नमः वैद्यवाहवे नान्यं शान्तपतये नमो नमः क्षयधारिकेतभ्यः भगवनामपतये नमो नमः संस्कृताय श्रीपदेभ्येनामपतये नमो नमः पतये नमो नमः आदिकेताय विद्यानामपतये नमो नमः भवस्ते जगदामपतये नमो नमः रुद्राय तदाभिनेक्षेत्राणामपतये नमो नमः सूर्याय हञ्चाय वराणामपतये नमो नमः रोहिताय स्थपतये रक्षाणामपतये नमो नमः मंत्रिणे वारदक्षाणामपतये नमो नमः भवतये वारवत्ताशधीनामपतये नमो नमः चैर्भोधानामपतये देवतीनामपतये नमो नमः कृतमेकाय भवते सत्पनामपतये नमः नमः सहमानाय व्याधनामपतये नमो नमः प्रभुराय संगने सेनानामपतये नमो नमः संगने शुद्धस्करानामपतये नमो नमः पंचदेवसायोनामपतये नमो नमः जैनवे भद्रायारण्यानामपतये नमो नमः संगाविभाजखाकं दुःखाविष्टनामपतये नमो नमः शिवध्यानकन्दरभ्यपकुन्दानामपतये नमो नमः श्रीशेखरजनाय गुञ्जानामपतये नमो नमः शिवध्यासनाभ्यः नमो नमः संभारेभ्यः थाने प्रत्यवान आसीने प्रत्याने प्रत्यवान सपथ्य जागृत प्रत्यवान तिष्ठभ्य धावभ्यस्तवो नमो नमः सभाभ्य सभापतिभ्यस्तवो नमो नमः स्वेभ्योष्मपतिभ्यस्तवो नमः व्याधनेभ्यो विविधेभ्यस्तवो नमो नमः वनाभ्यस्तकमलेभ्यस्तवो नमो नमः कृत्सेभ्यो कृत्सपतिभ्यस्तवो नमो नमः वनादेभ्यो वनादपतिभ्यस्तवो नमो नमः गणेभ्यो गणपतिभ्यस्तवो नमो नमः विरोभेभ्यो विश्वरूपेभ्यस्तवो नमो नमः महाभ्यक्षरगेभ्यस्तवो नमो नमः रथेभ्यो रथेभ्यस्तवो नमो नमः रथेभ्यो रथपतिभ्यस्तवो नमो सेनाभ्यस्तवो नमो नमः क्षत्रभ्यसङ्ग्रहेतभ्यस्तवो नमो नमः तक्षत्रभ्य भ्यस्तवो नमो नमः कुलारेभ्यः कर्मारेभ्यस्तवो नमो नमः पुंजस्तेभ्यो झालेभ्यस्तवो नमो नमः शुक्रधातन्मगभ्यस्तवो नमो नमः भवेभ्यस्तवो नमो नमः स्वभ्यस्तवो नमः भवाय रुद्राय नमः शर्वाय नमः सुमदये नमो नीलग्रीवाय श्रीगन्धाय नमः कवर्तने तव्यत्तगेशाय नमः सहस्राक्षाय शतधन्वने धावागिरिसाय चतुर्विष्णाय नमः मेढसवाय देशपदये नमः हस्वाय वामनाय नमः भरताय वृद्धये नमः वृद्धाय समर्थने नमः क्रियाय प्रथमाय नमः सवेदाय नमः शीघ्राय सेभ्याय नमः उर्म्याय नमः स्मन्याय नमः स्रोतस्याय सर्वेभ्याय ज्येष्ठाय कनिष्ठाय नमः पूर्वजाय दावराय नमः मध्यमाय नमः कल्पाय नमः खण्डाय बुद्धयाय नमः सोभ्याय प्रतिसर्याय भोयाय क्षेम्याय नमः उर्व्याय कल्याय नमः श्लोक्याय धावसान्याय नमः भवन्याय कक्षाय नमः श्रवाय प्रतिष्ठाय नमः सुरधाय नमः शूराय नमः नमः ब्रह्मणे नमः रोचनाय नमः बिल्मणे नमः श्रुताय नमः सेनाय नमः दुन्दुभ्याय नमः नमः धृतवे प्रमुखाय नमः दूताय प्रहिताय नमः संगणे शोभने नमः तीक्ष्णेश वेदाय नमः स्वायुधाय सुदन्वने नमः तृत्याय चाचाय नमः काजाय लीप्याय नमः सूर्याय रस्याय नमः राज्याय वैशन्ताय नमः कूप्याय जावत्याय नमः वंश्याय वृष्याय नमः मेघ्याय विद्याय नमः इन्द्रियाय नमः भोवात्याय लक्ष्म्याय नमः वासव्याय नमः सोमाय नमः सामराय धारणाय नमः शेंगाय नमः शुभे नमः उग्राय भीमाय नमः ग्रेमधाय दुर्योधाय नमः अन्द्रेतानि नमः हरिकेशभ्यो नमस्काराय नमः शम्भवे नमः जम्भवे नमः शङ्कराय नमः यस्कराय नमः शिवाय रुद्राय नमः सीत्याय गुरुयाय नमः भार्याय धार्याय नमः प्रधनराय दोत्तरणाय नमः राजाय राज्याय नमः शुकाय सैन्याय नमः सेनाय प्रभाक्याय नमः ईर्याय नमः प्रत्याय नमः केरुधराय क्षेयाय नमः कवर्तनाय नमः तये नमः गोजाय नमः तल्ल्याय केशाय नमः कात्याय नमः पुरेशाय नमः राजाय केशाय नमः पागुदयाय नमः नमः అయ్యా ఇక్కడ అందరూ కూర్చో అమ్మ అందరూ కూర్చుంటే స్వామీజీ ఏం చెప్తున్నారు వీలుగా అందరూ కూర్చోండి ఇక్కడ Mira, no.